रीत्या भक्ताः अत्र सम्मिलिताः सन्ति। तन्मात्रं न गुरूणां सन्निधौ वयम् अस्यां सभायां मीनाक्षी कल्याणं श्रावयितुम् उद्युक्ता इति महान् अनुग्रहः खलु। मीनाक्ष्याः विवाहोत्सव वर्णनात् पूर्वं सा मीनाक्षी का, कस्य पुत्री, कथं परमेश्वरेण सह विवाहः जातः इत्यादि विषयान् जिज्ञासे। मलयध्वज नाम कश्चित् पाण्ड्यराजः आसीत्। तस्य पत्नी काञ्चनमाला। मलयध्वज काञ्चनमाला दम्पत्योः सन्ततिः एव नासीत्। अच्चो, अहमग्रे वदामि, सन्ततिप्राप्त्यर्थं मलयध्वजः परमेश्वरं प्राप्तवान्। तत्र परस्वागतं कर्तुं साक्षात् महाविष्णुः आगच्छति। होमाग्नेः एकः पुरुषः उत्थाय पायसं दत्तवान्। पत्नी पायसं पीतवती। एतावदेव खलु। न होमाग्नेः वयस्का बालिका काचित् उत्थिता। सत्यम्, ईश्वरेण दत्तां बालिकां मलयध्वज काञ्चनमाला दम्पती मीनाक्षीति नाम कृत्वा महता प्रमोदेन अङ्गीकृतवन्तौ। मीनाक्षी इति अभिहिता सा बालिका शिस्तनसमायुक्ता आसीत् इति दुःखितौ तौ। किन्तु अशरीरिणि वा काचिदाश्वासयति स्म। कथमिव? यदा सा भाविनं स्वीयं पतिं द्रक्ष्यति तदा तस्याः तृतीयस्तनम् अपगच्छति इति। भवतु नाम। बालिका मीनाक्षी किं किं कृतवती, किं किं पठितवती इति सर्वं ज्ञातुमिच्छामि। बाल्ये वयसि क्रीडासक्ता आसीत् यद्यपि मीनाक्षी। यौवनप्राप्ते विद्यासक्ता शास्त्रे पारङ्गच्छति स्म। आयुधविद्यामधीत्य सर्वं शास्त्रं पूर्णं समधीतम्। हस्यारोहणमाश्वारोहणं कला च सर्वा समधीताः। पश्यति कालो पुनादा कला तु सैव मीनाक्षी। ये शौर्ये विक्रमहेव सुनेषु सक्ता अनवरतम्। पुत्रस्थाने सुस्थितपुत्रीं दृष्ट्वा पितरौ अमोदेता। राज्यं वोढुं समर्थां तां च जेतुं शत्रुनिश्शेषम्। अनेकप्प एतावत् विषयं पठितवती वा मीनाक्षी? सत्यम्। एवं वर्तमानायाः स्वपुत्र्याः मीनाक्ष्याः पट्टाभिषेकं कारयितुं निश्चयं करोति मलयध्वजः। किं पुत्र्याः पट्टाभिषेकः वा? अश्रुतपूर्वमिदम् असाध्यमिव भाति। सत्यं विरलोऽयं विषयः यत्र पुत्र्याः पट्टाभिषेकः कार्यते इति। मलयध्वजः महता वैभवेन तस्याः पट्टाभिषेकं कारितवान् इति ज्ञायते। मीनाक्षी कन्यायाः पट्टाभिषेकं गङ्गादीनदी जलाभिषेकम्। मलयध्वजराजस्य मनोहर्षणम्। समागतदेवतानमविर्भागः देव्याः सिंहासनारोहणम्। वैदिकैस्तघोषणैः पूरितं पुरं सर्वैरामालिकाराध्यवहनम्। देवकन्या देवगीतं गायन्ति देवासु व्यवहरन्ति मनुष्या इव। गोपयितुं आगताय गणदेशे मनाधारं च सौन्दर्यं तनोति। मीनाक्षी तुल्या तु दुर्लभा इह तस्याः शासनं तु सुप्रसिद्धं। तत्र ऐरावत समगजे वीथियात्रा प्रेक्षकाणां लोचनेषु प्रहर्ष जलम्। प्रेक्षकाणां लोचनेषु प्रहर्ष जलम्। एवं वर्तमानायाः मीनाक्ष्याः पिता मलयध्वजः दिवङ्गतः। एषा मीनाक्षी कदाचित् ब्रह्मणा चोदितस्य अगस्त्यस्य वचनात् मातुः अनुमतिं प्राप्य जैत्रयात्रां कृतवती। स्त्री काचित् जैत्रयात्रां करोति इति अहं विश्वासं कर्तुमपि न शक्नोमि।
अस्ति वा? मीनाक्षी यदा त्वं दृष्टवती तदा तस्याः तृतीयस्तनमपगतम्। ओ आश्चर्यं, स एव पतिः। मीनाक्षी भगवती स्यात्। अनन्तरं किं, विवाहेव खलु? आम् आम्, मधुरैनगरम् आगन्तुं परमेश्वरम् आमन्त्र्य मीनाक्षी कैलासात्र स्थितवती। अहमग्रे वदामि, शिवः मीनाक्ष्याः आमन्त्रणेन मधुरैनगरं प्राप्तवान्। तत्र परस्वागतं कर्तुं साक्षात् महाविष्णुः आगच्छति। सखी, मम महान् सञ्चयः। शिवस्तु पृथ्वीवासः खलु? तन्मात्रं न, सर्वभूषणः, गङ्गाधरः, कपालभृतपि। त्रिनेत्रत्वात् विरूपाक्षः च सर्वभूषणः, कपालभृत्, विरूपाक्षः, कृत्तिवासाः एतादृशं कुरूपिणं शिवं कथं वा परिणीतवती इति शङ्केऽहम्। सत्यं, शिवः कुरूपी एव आसीत्। एतादृशं शिवं दृष्ट्वा मीनाक्षी भयम् अनुभवेत् इति मत्वा महाविष्णुः रूपपरिवर्तनाय शिवं प्रार्थयते। इदानीमेव शिवः कल्याणसुन्दरः इति नामान्तरं प्राप्तवान्। कल्याणसुन्दरस्य स्वागतं महता कोलाहलेन कृतं मधुरैनगरवासिभिः। एतादृशः कल्याणसुन्दरः सर्वैः परिवृतः विवाहमण्डपं प्राप्तवान्। तत्र काञ्चनमाला रत्ननिर्मितपुष्पैः शिवस्य स्वागतं कुर्वती महता गर्वेण आत्मनः परिचयं कारितवती। शिवस्य पादपूजां कृत्वा परयोग्य उपचारान् अकरोत् श्रियासमेतः महाविष्णुः। अनन्तरं कन्यादानकर्ता महाविष्णुः स्वस्य तत्त्वभूतां मीनाक्षी स्वामुखे उपवेश्य त्रिवेदतत्त्वरूपाय परमेशाय दत्तवान्। वरदक्षिणारूपेण किं दत्तवान् महाविष्णुः? धनम्, आभरणं वा? पाण्ड्यराज्यमेव वरदक्षिणारूपेण दत्तवान् खलु? अनन्तरं मालापरिवर्तनं, राजहोमः, सप्तपदी, अग्निप्रदक्षिणमिति सर्वं यथाशास्त्रम् अभवत्। जगतः पितरं विभो दम्पती कथम् आशीर्भिः योजयामः इति हसन्तः ब्रह्मादयः ब्रह्मर्षयः सम्प्रदायम् अनतिक्रम्य वेदमन्त्रैः आशीर्वादं कृतवन्तः। अग्रज, विवाहोत्सवेषु प्रामुख्यं वहति भोजनम्। आगतानां सर्वेषां बुभुक्षा न भवति वा इति जिज्ञासा मम महती वर्तते। भोजनप्रियायाः इयं जिज्ञासा उचिता एव। अवश्यं भवत्येव। सर्वे मुनयः ब्राह्मणाः च चन्दनैः माल्यैः अर्चिताः, यथा योग्यं भाविताश्च भोजनार्थम् आमन्त्रिताः। सर्वे षड्रुचिभिः विचित्रैः भक्ष्यैः परमां तृप्तिं प्राप्तवन्तः। विवाहभक्ष्यरुचिकरं व्यञ्जनं प्रमोदकं तद्गौरवप्रसादात् सम्पूरितं हि उदरं विविधानि भक्षणानि मधुराणि रुचिकराणि पक्वान्यपि फलानि सर्वाण्यपि चित्राणि। वदितसारतक्रं रसप्रधानभक्ष्यं शतौलदन्तधूपं पयोहिवंशनिर्णं विचित्रभक्ष्यभोजे अनपूर्णदोषपाने कृत्वापि चाष्टदेव पिबन्ति सागिरोणाम्। सुखाबुधो हि मनसि प्रजाति निःस्रहञ्च यदक्षितुं न शक्यम् इति कुर्वते तदेव। अन्नपूर्णपक्वं बहुप्रकारस्वादुम् अभुक्तविधिविशाखं वधूसमेत शिवः। एवम् अनन्तरैः भक्ष्यैः तृप्ताः ब्रह्मादयः ऋषयः प्रस्थिताः। इदानीमेव अस्य विवाहोत्सवस्य अतिमुख्यांशः संकृतः। एवं विवाहः समाप्तः, भोजनमपि अभवत्। इतोपि मुख्य अंशः किं भवति वा इति जिज्ञासेऽहम्। विवाहमण्डपे अवशिष्टानकराशिं दृष्ट्वा पाकशालाधिकारिणः काञ्चनमालां निवेदयन्ति स्म। आं शाकसूपादीनि भोज्यवस्तूनि अपूपानि गुडमधुशर्करादीनि विविधानि भक्ष्याणि अवशिष्टानि सन्ति इति उक्तवन्तः। तेषां वितरणं कथं वा कर्तव्यमिति भ्रान्तः
भोक्तुं समय एव नासीत् कृपया तं उदरपूर्णं भोजय इति उक्तवान् ततः काञ्चनमालायाः अन्नसमृद्धिकरम् अपाचिकीयेषु परमेश्वरः कुम्भोदरस्य जठरं प्रविष्टवान्। श्रूयतां शिवस्य लीलारूपः कुम्भोदरस्य भोजनोत्सवः। देव्याः गर्वम् अपनेतु काम ईशः अपनेतु काम ईशः किङ्करस्य जठरं प्रविश्य संस्थितश्च किङ्करस्य जठरं प्रविश्य संस्थितश्च महानसं प्रवेश्य भक्षणानि दत्त्वा भोक्तुमेन प्रार्थयत किङ्करश्च नत्वा भोक्तुमेन प्रार्थयत किङ्करश्च नत्वा नैव एतद्भोक्तुं कथं शक्यमिति सः पृच्छति स्मरोषात् कथं शक्यमिति सः पृच्छति सरोषात् चकिताः प्रत्यासो अन्धराशु कृत्वा भोक्तुमेन प्रार्थयत किङ्करश्च नत्वा भोक्तुमेन प्रार्थयत किङ्करश्च नत्वा प्रथमपरिशेषणश्च किङ्करस्तु कृत्वा किङ्करस्तु कृत्वा अपर्याप्तं दृष्ट्या स लोकते स्वसर्वा अपर्याप्तदृष्ट्या स लोकते स्वसर्वान् माताः भोज्यानि अक्षरेण दत्त्वा अक्रमेण दत्त्वा मुक्षया पीडितः लोकते स्वसर्वान् बुभुक्षया पीडितः लोकते स्वसर्वान् पञ्चप्राणाहुतीः परिश्रमेण कृत्वा परिश्रमेण कृत्वा बुभुक्षया पीडितः लोकते स्वसर्वान् बुभुक्षया पीडितः लोकते स्वसर्वान् मृत्युजटा विलम्बेन किङ्करस्तु रोषात् किङ्करस्तु रोषात् महानसंभाविवेश अन्नकूटरत्नम् महानसंभाविवेश अन्नकूटरत्नम् दृष्टिपथं प्रविष्टानि भक्षणानि भुक्त्वा भक्षणानि भुक्त्वा अपूपानि असङ्ख्यानि कवलितानि तेन अपूपानि असङ्ख्यानि कवलितानि तेन पाकगृहे नियुक्ताः भ्रान्तानि जाताः दिग्भ्रान्तानि जाताः भाण्डसहितदुग्धानि पीतवन्तः दृष्ट्वा भाण्डसहितदुग्धानि पीतवन्तः कृत्वा प्रार्थितेन सुरद्रुमेण सृष्टभक्ष्यं सर्वम् अवलेहाय तस्य विस्मयं च येन अवलेहाय तस्य विस्मयं च येन शुचो इदानीं किं वा जायेत इति अहं ऊहां कर्तुमपि न शक्नोमि अधुना कुम्भोदरस्य चेष्टाः दृष्ट्वा अहमपि भ्रान्ता एवमेतेषां सम्भ्रमं दृष्ट्वा मीनाक्षी प्रत्यक्षमागत्य बहून् उपायान् अकरोत् कुम्भोदरस्य बुभुक्षां शमयितुं। किन्तु कुम्भोदरस्य बुभुक्षा पिपासा वा न निवारिता एव एवं पिपासाकुलं कुम्भोदरं दृष्ट्वा मीनाक्षी तस्य दाहोपशमनाय पतिं याचयते स्म काञ्चनमाला अपि अन्नसमृद्धात्मना कृतं विकथनं श्रुत्वा लज्जिता जाता शिवः अपि कुम्भोदरद्वारा तं नाटकं संकृतवान् अन्यस्मिन् दिने देवाः अगस्त्य प्रमुखाः ऋषयः पाण्ड्यदेवस्य शिवस्य पट्टाभिषेकमकारयन्। सोऽपि राज्ञा मीनाक्षा सह भुवं सुदीर्घकालं पालितवान्। एवं बहुसहस्रवर्षान् पालयित्वा देवलोकं गतौ इमौ दिव्यदम्पती एवं परमेश्वरस्य मीनाक्षी कल्याणरूप लीला श्रवणेन सन्तुष्टाः अस्माकं गुरवः अस्मान् अनुगृह्णन्तु इति प्रार्थयामहे। इत्यावत् उक्त्वा इदं चापगीतम् उपसंहरामः। वदतु वदतु संस्कृतं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलं जयतु जयतु भारतं वदतु वदतु संस्कृतं